पादाउचेते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरोदशजितवैश्यः प्रतिभागशूद्रो वजायत चन्द्रमा मनसो जातचक्षुः सूर्यो वजायत श्रोत्राद्वायुश्च प्राणस्य मुखाद्गिरजायत नाभ्यायासेदन्तरिक्षगुङ्गशेषणोर्देवभौ समवर्तताभ्यां भूमृदेशः श्रोत्रा तथा लोकान् कल्पयन्नायपुरुषेण हविखादेवा जिज्ञमतन्वतबसन्तो स्यासीदाजं ग्रीक्मैद्मः सर्धवेः सप्तास्यासं परिधयस्त्रिः सप्तसमिधः कृताः देवायज्ञन्तन्वान अवदनन् पुरुषं पसुं जनेन यजनमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नाते अनागं महिमानः सचन्तजद्रपूर्वे साद्याः सन्ति देवाः अद्भ्यः संहृतः पृथिव्यैरसाश विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाविदधद्रूपमेति तन्मृतस्य देवत्वामाजानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वते मृत्युमेति नान्यः वन्धः विद्यते अनाय प्रजापतिशरति गर्भेऽन्तरजायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् तस्तुर्हुवनानि विश्वाजो देवेभ्य आद